अथातः शल्याहरणविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। वक्रर्जुतिर्यगूर्ध्वाधः शल्यानां पञ्चधा गतिः। ध्यामं शोफरुजावन्तं स्रवन्तं शोणितं मुहुः। अभ्युद्गतं बुद्बुधवत्पिटिकोपचितं व्रणम्। मृदुमांसं च जानीयादन्तः शल्यं समासतः। विशेषात्वग्गते शल्ये विवर्णः कठिनायतः। शोफो भवति मांसस्थे चोषः शोफो विवर्धते। पीडनाक्षमतापाकः शल्यमार्गो न रोहति। पेश्यन्तरगते मांसप्राप्तवच्छ्वयथुं विना। आक्षेपस्नायुजालस्य संरम्भस्तं भवेदनाः। स्नायुगे दुर्हरञ्चैतत्सिराध्वानं सिराश्रिते। स्वकर्मगुणहानिः स्यात् स्रोतसां स्रोतसि स्थिते। धमनीस्थे निलो रक्तं फेनयुक्तमुदीरयेत्। निर्यातिशब्दवान् स्याच्च हृल्लासः साङ्गवेदनः। सङ्घर्षो बलवानस्थिसन्धिप्राप्ते स्थिपूर्णता। नैकरूपारुजोस्थिस्थे शोफस्तद्वच्च सन्धिगे। चैष्टानिवृत्तिश्च भवेताटोपः कोष्ठसंश्रिते। आनाहोन्नशकृन्मूत्रदर्शनञ्च व्रणानने। विद्यान्मर्मगतं शल्यं मर्मविद्धोपलक्षणैः। यथास्वञ्च परिस्रावैस्त्वगादिषु विभावयेत्। रुह्यते शुद्धदेहानामनुलोमस्थितं तु तत्। दोषकोपाभिघातादिक्षोभाद्भूयोऽपि बाधते। त्वं नष्टे यत्र तत्र स्युरभ्यङ्गस्वेदमर्दनैः। रागरुग्दाहसंरम्भा यत्र चाज्यं विलीयते। आशुशुष्यति लेपो वा तत्स्थानं शल्यवद्वदेत्। मांसप्रणष्टं संशुद्ध्याकर्शनाच्छ्लतता गतम्। क्षोभाद्रागादिभिः शल्यं लक्षयेत्तद्वदेव च। पेश्यस्थिसन्धिकोष्ठेषु नष्टम् अस्थिषु लक्षयेत्। अस्नामभ्यञ्जनस्वेदबन्धपीडनमर्दनैः। प्रसारणाकुञ्चनतः सन्धिनष्टं तथास्थिवत्। नष्टे स्नायुशिरास्रोतो धमनीष्वसमे पथि। अश्वयुक्तं रथं खण्डचक्रमारोप्य रोगिणम्। शीघ्रन्नयेत्ततस्तस्य संरम्भाच्छल्यमादिशेत्। मर्मनष्टं पृथन्नोक्तं तेषां मांसादिसंश्रयात्। सामान्येन सशल्यन्तु क्षोभिण्यक्रियया सरुक्। वृत्तं पृथुचतुष्कोणं त्रिपुटं च समासतः। अदृश्यशल्यसंस्थानं व्रणाकृत्या विभावयेत्। तेषामाहरणोपायौ प्रतिलोमानुलोमकौ। अर्वाचीनपराचीने निर्हरेत्ताद्विपर्ययात्। सुखाहार्यं यश्चित्वा ततस्तिर्यग्गतं हरेत्। शल्यन्न निर्घात्य मुरः कक्षावङ्क्षणपार्श्वगम्। प्रतिलोममनुत्तुण्डं छेद्यं पृथुमुखं च यत्। नैवाहरेद्विशल्यघ्नं वा निरुपद्रवम्। अथाहरेत्करप्राप्यं करेणैव इतरत्पुनः। दृश्यं सिंहाहिमकरवर्मिकर्कटकाननैः। अदृश्यं व्रणसंस्थानाद्ग्रहीतुं शक्यते यतः। कङ्कभृञाह्वकुररशरारीवायसाननैः। सन्दन्भ्यत्वगादिस्थन्तालाभ्यां सुशिरं हरेत्। सुशिरस्थन्तु नलकैः शेषं शेषैर्यथा यथम्। शस्त्रेण वा विषस्यादौ ततो निर्लोहितं व्रणम्। कृत्वा घृतेन संस्वेद्य बद्धाचारिकमादिशेत्। शिरास्नायुविलग्नं तु चालयित्वा शलाकया। हृदये संस्थितं शल्यन्त्रासितस्य हिमाम्बुना। ततस्थानान्तरं प्राप्तमाहरेत्तद्यथा यथम्। यथा मार्गं दुराकर्षं अन्यतोऽप्येवमाहरेत्। अस्थिदष्टे नरं पद्भ्यां पीडयित्वा विनिर्हरेत्। इत्यशक्ये सुबलिभिः सुगृहीतस्य किङ्करैः। तथाप्यशक्ये वारङ्गं वक्रीकृत्य धनुर्जया। सुबद्धं वक्त्रकटके बध्नीयात् सुसमाहितः। सुसंयतस्य पञ्चाङ्ग्या वाजिनः कषयाथतम्। ताडयेदिति मूर्धानं वेगेनोन्नमयन् यथा। उद्धरेच्छल्यमिवं वा शाखयां कल्पयेत्तरोः। बद्धा दुर्बलवारङ्गं कुशाभिः शल्यमाहरेत्।
श्वयथुग्रस्तवारङ्गं शोभमुत्पीड्य युक्तितः मुद्गराहतया नाड्या निर्घात्योत्तुण्डितं हरेत् तैरेव चानयेन्मार्गममार्गोत्तुण्डितं तु यत् मृदित्वा कर्णिनां कर्णन्नाड्यास्येन निगृह्य वा अयस्कान्तेन निष्कर्णं विवृतास्य मृजुस्थितम् पक्वाशयगतं शल्यं विरेकेण विनिर्हरेत् दुष्टवातविषस्तन्यरक्ततो यादिचूषणैः कण्ठस्रोतो गते शल्ये सूत्रं कण्ठे प्रवेशयेत् बिसेनात्ते ततः शल्येऽपि संसूत्रं समं हरेत् नाड्या नितापितां क्षिप्त्वा शलाकामप्थिरीकृताम् आनयेज्जातुषं कण्ठाज्जतुदिग्धामजातुषम् केशोन्दुकेन पीतेन द्रवैः कण्टकमाक्षिपेत् सहसा सूत्रबद्धेन वमतस्तेन चेतरत् अशक्यं मुखनासाभ्यामाहर्तुं परतो नुदेत् अप्पानस्कन्धगाताभ्यां ग्रासशल्यं प्रवेशयेत् सूक्ष्माक्षिव्रणशल्यानि क्षौमवालजलैर्हरेत् अपां पूर्णं विधुनुयादवाक्षिरसमायतम् वामयेच्चामुखं भस्मराशौ वा निखनेन्नरम् कर्णेऽम्बुपूर्णे हस्तेन मथित्वा तैलवारिणी क्षिपेदधो मुखन्नर्णं हन्याद्वाचूषयेत वा कीटे स्रोतो गते कर्णं पूरयेल्लवणाम्बुना सुक्तेन वा सुखोष्णेन मृते क्लेदहरो विधिः जातुषं हेमरूप्यादिधातुजञ्च चिरस्थितम् ऊष्मणा प्रायशः शल्यं देहजेन विलीयते मृद्वेणुदारुशृङ्गास्थिदन्तवालोपलानिन विषाणवेण्वयस्तालदारुशल्यञ्चिरादपि प्रयो निर्भुज्यते तद्धि पचत्याशुपलासृजी शल्ये मांसावगाढे चेत्सदेशो न विदह्यते ततस्तं मर्दनस्वेदशुद्धिकर्षणबृंहणैः तीक्ष्णोपनाहपानान्नघनशस्त्रपदाङ्कनैः पाचयित्वा हरेच्छल्यं पाटनैषणमेदनैः शल्यप्रदेशयन्त्राणामवेक्ष्य बहुरूपताम् तैस्तैरुपायर्मतिमान् शल्यं विद्यात्तथा हरेत् इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने शल्याहरणविधिर्नामाष्टाविंशोऽध्यायः।